ओं श्रीं ह्रीं क्लीं ग्लौं गं गणपतये नमः। वरवरद सर्वजनं मे वशमानय स्वाहा। ओं ऐं ह्रीं श्रीं श्रीमात्रे नमः। शिवशक्त्यैकरूपिण्यै ओं नमः शिवाय। ओं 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 श्रीगुरुभ्यो नमः। मुगिलचल्लवेणुगोपालदत्तात्रेय नमः। ओं श्रीगुरुभ्यो नमः। दाटी पञ्चकम्। पादुके यतिराजस्य कथयन्ति यथाज्ञया तस्य दाशरथे पादौ शिरसा धारयाम्यहम्। पाषण्डद्रुमषण्डदावदहनश्चार्वाकशीलाशनिः बौद्धद्वान्तनिरासवासरपतिर्जैनेक नैनेभकण्ठीरवः मायावादिभुजङ्गभङ्गगरुडस्त्रैविद्यचूडामणिः श्रीरङ्गेश जय जयध्वजो विजयते रामानुजोऽयं मुनिः। पाषण्डषण्ड गिरिखण्डन वज्रदण्डाः प्रचन्न बौद्धमकरालय मन्ददण्डाः वेदान्तसार सुखदर्शनदीपदण्डाः रामानुजस्य विलसन्ति मुने श्रीदण्डाः। चारित्रोद्धारदण्डं चतुरनयपधालं क्रियाकेतुदण्डम् सद्विद्यादीपदण्डं सकलकलिकथा संहृते कालदण्डं त्रय्यन्तालमृतं त्रय्यन्तालम्बदण्डं त्रिभुवनविजयच्छत्रसौवर्णदण्डं दत्ते रामानुजार्य प्रतिकथकशिरो वज्रदण्डं त्रिदण्डं त्रय्या माङ्गल्यसूत्रं त्रिदायुगपयुगरोहणालम्बसूत्रं सद्विद्यादीपसूत्रं सगुणनयविदां सम्पदां हारसूत्रं प्रज्ञासूत्रं बुधानां प्रशमधनमनः पद्मिनीनालसूत्रं रक्षासूत्रं मुनीनां जयति यतिपतेर्वक्षसि ब्रह्मसूत्रं पाषण्डसागरमहाबडवामुखाग्निः श्रीरङ्गराजचरणाम्बुजमूलदासः श्रीविष्णुलोकमणिमण्डपमार्गदायी रामानुजो विजयते यतिराजराजः इति दाटीपञ्चकं सम्पूर्णम्। यतिपञ्चकम् वेदान्तवाक्येषु सदा रमन्तः भिक्षान्नमात्रेण चतुष्टिमनन्तः विशोकमन्तःकरणे रमन्तः औपीनवन्तः खलु भाग्यवन्तः मूलं तरो केवलमाश्रयन्तः पाणिद्वयं भोक्तुममन्त्रयन्त्रयन्तः त्रियं च गन्धामिव गुत्सयन्तः औपीनवन्तः खलु भाग्यवन्तः देहादिभावं परिमार्जयन्तः आत्मानमात्मन्यवलोकयन्तः नान्तं न मध्यं न बहिर्स्मरन्तः औपीनवन्तः खलु भाग्यवन्तः स्वानन्दभावे परितुष्टिवन्तः संशान्तसर्वेन्द्रियदृष्टिमन्तः अहर्निशं ब्रह्मणि ये रमन्तः औपीनवन्तः खलु भाग्यवन्तः ब्रह्माक्षरं पावनमुच्चरन्तः पतिं पशूनां हृदि भावयन्तः
भिक्षासनादिक्षु परिभ्रमन्तः कौपीनवन्तः खलु भाग्यवन्तः कौपीनपञ्चरत्नस्य मननं जातियो नरः विरक्तिं धर्मविज्ञानं लभते नात्र संशयः इति श्रीशङ्करभगवत्पादविरचितं यतिपञ्चकं सम्पूर्णम्। ॐ यतिराजविंशतिः। ॐ यस्तुतिं यतिपतिप्रसादनीं व्याजहारयतिराजविंशतिं तं प्रपन्नजनचातकाम्बुदं नौमि सौम्यवरयोगिपुङ्गवं यस्तुते यतिपतिप्रसादनीं व्याजहारयतिराजविंशतिं तं प्रपन्नजनचातकाम्बुदं नौमि सौम्यवरयोगिपुङ्गवं श्रीमाधवाङ्घ्रिजलजद्वयनित्यसेवा प्रेमा विलासय पराङ्कुशपादभक्तं कामादिदोषहरमात्मा पदाश्रितानां रामानुजं यतिपतिं प्रणमामि मूर्ध्ना श्रीरङ्गराजचरणम्बुजराजहंसं श्रीमत्पराङ्कुशपदम्बुजभृङ्गराजं श्रीभट्टनाथपरकालमुकाब्जमित्रं श्रीवत्ससेन शरणं यतिराजमीडे वाचा यतीन्द्रमनसा वपुषा च युष्मत् पादारविन्दयुगलं भजतां गुरूणां पुराधिनाथ कुरुकेशमुखाद्य पुंसां पादानुचिन्तनपरः सततं भवेयम्। नित्यं यतीन्द्र तव निदिव्यवपुस्मृतौ मे सक्तं मनो भवतु वाग्गुणकीर्तनेऽसौ कृत्यं च दास्यकरणे तु करद्वयस्य वृत्यन्तरेस्तु विमुखं करणत्रयं च अष्टाक्षराज्यमनुराजपदत्रयार्ध निष्ठां ममात्र वितराज्य यतीन्द्रनाथ शिष्टाग्रगण्यजनसेव्य भवत्पदाब्जे पृष्ठास्तु नित्यमनुभूय ममास्य बुद्धिः अल्पापि मे न भवदीयपदाब्जभक्तिः शब्दादिभोगरुचिरन्वह मेधतेह मत्पापमेव हि निदानमुपश्ममुष्यमनान्यत् तद्वारयार्ययतिराजदयैकसिन्धो वृत्त्या पुंस्वः मीदृशोपे श्रुत्यादिसिद्धनिखिलात्मगुणाश्रयोऽयम् इत्यादरेण कृतिनोऽपि मिदः प्रवक्तुम् अद्याभिवञ्चनपरोऽत्र यतीन्द्रवत्ते दुःखावहोह अहमनिशं तव दुष्टचेष्टः शब्दादिभोगनिरतः शरणागताख्यः त्वत्पादभक्तदिवशिष्टजनौघमध्ये मिथ्याचरामि यतिराज ततोऽस्मि मूर्धः नित्यं त्वहं परिभवामि गुरुं च मन्त्रं तद्देवतामपि न किञ्चिदहोभिभेमि इत्थं षटोऽप्यषटवद्भवदीयसङ्घे पृष्ठश्चरामि यतिराज ततोऽस्मि मूर्खः आहन्त मनसा क्रियया च वाचा योऽहं चरामि सततं त्रिविधापचारान् सोऽहं तव प्रियकरः प्रियकृद्वदेव कालं न यामि यतिराज ततोऽस्मि मूर्खः
पापे कृते यदि भवन्ति भयानुताप लज्जा करणमस्य कथं घटेत मोहेन मे न भवतीह भयादिलेशः तस्मात् पुनः पुनरघं यतिराज कुर्वे अन्तर्बहिः सकलवस्तुषु सन्तमीशम् अन्तः पुरः स्थितमिवाहमवीक्षमाणः कन्दर्पवस्य हृदयं सततं भवामि अन्तत्वदग्रगमनस्य यतीन्द्रनार्हः तापत्रयी जनितदुःखनिपातिनोऽपि देहस्थितौ मम रुचिस्थो न तन्निवृत्तौ एतस्य कारणमहो मम पापमेव नाथत्वमेव हरस्तद्यतिराजशीघ्रम् वाचामगोचरमहागुणदेशिकाग्र्य पूरादिनादकदिताकिलनैत्यपात्रं येषोऽहमेव न पुनर्जगति दृशस्तत् रामानुजार्यकरुणैव तु मद्गतिस्ते शुद्धात्मया मुनगुरूत्तमपूरनादा भट्टाख्यदेशिकवरोक्तसमस्तनैक्यम् अद्यास्त्य संकुचितमेव मयीह लोके तस्माद्यतीन्द्रकरुणैव तु मद्गतिस्ते शब्दादिभोगविषया रुचिरस्मदीया नष्टा भवत्विह भवद्दयया यतीन्द्र त्वद्वासदासगणनाचरमावधौ यः तद्दासतैकरसता अव्यविरता रसता विरता ममसु रोच्यग्रवेद्य निज दिव्यगुणस्वरूपः प्रत्यक्षतामुपगतस्त्विह रङ्गराजः वश्यः सदा भवति ते यतिराज तस्मात् शक्तः स्वकीयजनपापविमोचने त्वं कालत्रयेऽपि करणत्रयनिर्मिता ते पापक्रियस्य शरणं भगवत्क्षमैव सा च त्वयैव कमलारमणेर्दिता यत् क्षेमति स एव हि यतीन्द्रभवच्छ्रितानाम् श्रीमान्यतेन्द्र तव दिव्यपदाब्जसेवां श्रीशैलनाथकरुणापरिणामदत्तां तामन्वहं मम विवर्धयनाथ तस्याः कामं विरुद्धमखिलं च निवर्तय त्वं विज्ञापनं व्यदिदमद्य तु मामकीनम् अङ्गीकुरुष्व यतिराजदयाम्बुरासि अज्ञोऽयमात्मा गुणलेशविवर्जितश्च तस्मादनन्यशरणो भवतीति मत्वा इति यतिकुलधुर्यमेधमानैः श्रुतिमधुरैरुदितैः प्रकर्षयन्तं वरवरमुनिमेव चिन्तयन्ति मतिरियमेति निरत्ययं प्रसादम् इति श्री यतिराजविंशति स्तोत्रं सम्पूर्णं। लोकाः समस्ताः सुखिनो भवन्तु, लोकाः समस्ताः सुखिनो भवन्तु, लोकाः समस्ताः सुखिनो भवन्तु। ओम शांति शांति शांति। स्वस्ति।